वक्तारमासाद्ययमेव नित्या सरस्वती स्वार्थसंविधासी निरस्तदुस्तर्ककलङ्कपङ्का नमामि तं शङ्करवर्जितं हरिम्। सर्वेपि श्रेयः आत्मनः इच्छन्ति। श्रेयसश्च साधनं धर्मः, स च धर्मः वेदेषु प्रतिपादितः। अत एव वेदस्य सर्वापेक्षया महत्त्वम्। श्रेयस्साधनोपदेशात् यच्च श्रेयस्साधनं प्रमाणान्तरेण अस्माभिः नाधिगन्तुं शक्यते तत् वेदेन उपदिश्यते। तदुक्तं प्रत्यक्षेण अनित्या वा यस्तूपायो न बुध्यते एनं विदन्ति वेदेन तस्मात् वेदस्य वेदता। तथा च प्रमाणान्तरेण अनधिगतस्य श्रेयस्साधनस्य उपदेशात् वेदस्य अस्ति सर्वोत्कृष्टं महत्त्वम्। तादृशो वेदः ऋग्यजुस्सामाथर्वभेदे चतुर्था विभक्तो अस्ति। स सर्वोऽपि वेदः अस्माभिः यथा सम्प्रदायं समधिगन्तव्यः। इत्युक्ते यैः स्वपित्रादिपरम्परया या वेदशाखा सम्प्रदाये पठ्यते तस्याः शाखायाः अध्ययनम् अवश्यं कर्तव्यम्। तदपि वेद एव उक्तं तस्मात् स्वाध्यायोऽध्येतव्यः। परम्पराप्राप्तायाः स्वशाखायाः अध्ययनम् अवश्यं कर्तव्यम् इत्यर्थः। तादृशस्य परम्पराप्राप्तवेदाध्ययनस्य अकरणे प्रत्यवायो भवति इत्यपि शास्त्रेषु उक्तम्। अनधीयाना व्रात्या भवन्ति। अतः तादृशव्रात्यतादोषः अस्माकं मा भूत् इत्येतदर्थं वेदः अवश्यम् अध्येयः, वेदार्थश्च अवश्यं ज्ञातव्यः। ततः वेदोदितानि कर्माणि अनुष्ठेयानि। तत्रापि फलाभिसन्धिमन्तरा तानि कर्माणि अनुष्ठीयन्ते चेत् तदानीं चित्तस्य शुद्धिर्भवति। यस्य पुंसः चित्तं शुद्धं भवति सः अध्यात्मतत्त्वमधिगन्तुं समर्थो भवति। शुद्धचित्तः पुरुषः गुरूपदेशेन अध्यात्मतत्त्वम् अधिगत्य अनन्तरं मुक्तेर्भाजनं भवति। सर्वस्यापि अस्य निदानं वेदाध्ययनम् इति कृत्वा वेदाध्ययनं सर्वेषाम् अस्माकम् अतितराम् आवश्यकम्। यः वेदमधीतवान् विप्रः तस्मिन् विप्रे सर्वापि देवताः वसन्ति इति श्रुतिरेव कथयति। यावतीर्वै देवतास्ताः सर्वा वेदविधिब्राह्मणे वसन्ति इति। यथा देवतायतने अस्माकं श्रद्धा, तत्र देवतायतनं गन्तव्यं, तत्र च भगवान् नमस्करणीयः इति। यः वेदवित् ब्राह्मणः स एव देवतायतनस्वरूपः। सर्वासां देवतानां वेदविधिब्राह्मणे निवासस्य श्रुता उक्तत्वात् तादृशो ब्राह्मणः यद्यस्माभिः
यदस्माभिर्नमस्क्रियते तदा सर्वाः अपि देवताः नमस्कृताः भवन्ति इति एतावान् महिमा वेदविदो ब्राह्मणस्य प्रतिपादितः। अतः वेदाध्ययनं वेदोक्तकर्मानुष्ठानं च सर्वेषाम् अस्माकम् आवश्यकम्। तदिदं भगवत्पादैः अभिहितं वेदो नित्यमधीयतां तदुदितं कर्म स्वनुष्ठीयताम् इति। वेदः अवश्यमध्येतव्यः, वेदोक्तानि कर्माणि अनुष्ठेयानि। पूर्वस्मिन् काले सर्वेपि वेदमधीयानाः आसन्, वेदोक्तानि कर्माणि अनुतिष्ठन्तः आसन्, तेन स्वीयं जन्म पावयन्तः आसन्। अधुना तादृशाः श्रद्धालवः पुरुषाः विरलाः सन्ति। तथापि भगवत्कृपया अधीतवेदाः तत्र तत्र दृश्यन्ते। तादृशाः वैदिकोत्तमाः अस्माभिः सभाजनीयाः। तेभ्यः अवश्यम् अस्माभिः प्रोत्साहो देयः। तथा सति ते वेदविद्यायाः प्रचारं कर्तुं पारयेयुः। अनया दृष्ट्या तत्र तत्र अस्माभिः वेदसम्मेलनानि प्रवर्त्यन्ते, वेदविद्वांसश्च सम्मान्यन्ते, वेदपरीक्षाः प्रचाल्यन्ते। तत्र उत्तीर्णाः विद्यार्थिनः विशेषतः पुरस्क्रियन्ते। एवं रीत्या वेदविद्यायाः प्रचारो भवतु इत्यस्माकम् आशयः। अस्मिन् वर्षे अत्र वेदसम्मेलनं प्रचलतीति नितरां मोदामहे। भगवत्पादशङ्कराचार्यैः प्रतिष्ठापितेषु चतुराम्नायपीठेषु दक्षिणस्यां दिशि प्रतिष्ठापिते शृङ्गगिरिशारदापीठे 34तमाः आचार्यवर्याः आसन्। अस्मत्परमगुरुचरणाः प्रातस्मरणीयाः जगद्गुरु श्री चन्द्रशेखरभारती महास्वामिनः। ते सर्वेषु शास्त्रेषु अकुण्ठितं पाण्डित्यम् अवाप्तवन्तः। सदा आत्मध्यानपराः आसन्। सर्वान् लोकान् बहुधा अनुगृहीतवन्तः आसन्। तेषां नाम्नः उच्चारणमेव महते श्रेयसे अवकल्पते। ते च महापुरुषाः इतः शतवर्षपूर्वं सन्न्यासदीक्षामवाप्य शृङ्गगिरिशारदापीठाधिपत्यं स्वीकुर्वन्। तेषां सन्न्यासदीक्षायाः शतवर्षपूर्तिम् अभिलक्ष्य इदं वेदसम्मेलनम् अत्र प्रवर्त्यते इति नितरां प्रमोदस्थानम्। अत्र अमेरिकादेशे शृङ्गेरी विद्याभारती फौण्डेशन् इति नाम्नी अस्मदीया संस्था इदं सम्मेलनम् आयोजयति। अस्माकं प्रियतमः अन्तेवासी यज्ञसुब्रह्मण्यार्यः विशेषतः अस्य सम्मेलनस्य आयोजकः इति नितरां वदामहे। अस्मिन् देशे वर्तमानाः अधीतवेदाः वैदिकाः अस्मिन् सम्मेलने भागं वहन्ति। ते च अत्र विशेषतः सम्मान्यन्ते। अनेन च अस्मिन्नपि देशे वेदविद्यायाः प्रचारो भवति।
अस्माकम् आशयः। अनेन भूततमेन उद्देशेन क्रियमाणम् इदं सम्मेलनं भगवत्याः शारदाम्बायाः भगवत्पादशङ्कराचार्याणां च कृपापूरेण निर्विघ्नं सम्पद्यताम्। अत्रत्याः वैदिकाः नितरां सन्तुष्टाः सन्तः वेदविद्याप्रचारे इतोपि विशिष्टां श्रद्धां प्रदर्शयिष्यन्तीति विश्वसिमो वयम्। अत्र समवेताः सर्वेपि भगवतः चन्द्रमौळीश्वरस्य भगवत्याः शारदाम्बायाश्च कृपया सर्वाणि श्रेयांसि समाकुर्वन्तु इत्याशास्ति।